नमो नमः। अजयं भारतमिति वार्तावाहिन्यां समेषां स्वागतम्। अद्यतन अस्माकं चर्चाविषयः कतर् भारतयोर्मध्ये दौत्यसम्बन्धः इति। सद्यैव 7 जनाः भारतीयजलसेनातः सेवानिवृत्ताः अधिकारिणः तत्र कतर् देशे निगृहीताः सन्ति। तद्विषये अपि ईषद् विचारयामः वयम्। आदौ कोऽयं राष्ट्रः? मध्यप्राच्ये अत्यन्तं लघुराष्ट्रः अयं तत्प्रान्त अर्थात् स्थानिकमध्यप्राच्यराज्येषु भूवैशाल्यतः पश्यामश्चेत् लघुतमस्तावत् बहरैन् इति। भारतापेक्षया अस्य भूवैशाल्यतः पुनः पश्यामश्चेत् परिमाणम् अत्र दृश्यते चित्रे। अत्र कतर् देशे जनसङ्ख्या 2.6 मिलियन् वर्तते, अर्थात् 26 लक्षपरिमिताः जनाः तत्र निवसन्ति। तेषु 23 लक्षजनाः न स्थानिकाः अपि तु प्रवासिनः। उपसप्तलक्षमिताः भारतीयाः अपि कतर् देशे अधुना कार्यरताः सन्ति, अर्थात् तेषां जनसङ्ख्यायां चतुर्थांशः भारतीयानामेव। एनं राज्यं पालयति अधुना तमीम् बिन् हमद् अल् तानी इति। अस्य राष्ट्रस्य राजधानी दोहा। 22 वर्षे 2022 तस्मिन् वर्षे अगस्त मासे भारतीयजलसेनानिवृत्ताः अधिकारिणः कतर् देशे निबद्धाः। तस्य सर्वकारेण अभियोगः गूढचर्यं, तद्वारा राजद्रोहः। तदारभ्य एते 7 भारतीयाः तत्र कारागारेषु बद्धाः सन्ति। अभियोगः तीव्रतरः इत्यनेन विशेषतः इमे एकान्तकारावासे अर्थात् सालिटरी कन्फैन्मेण्ट् इति यदुच्यते, यथा एकः अन्यं न पश्येत् तथा स्थापिताः। स्थानीयभारतीयदूतावासः एकमासपर्यन्तमपि एतद्विषये न सूचित एव। यदा सूचितः तस्मादारभ्य भारतसर्वकारः एतद्विषये प्रत्यक्षतया कतर् प्रभुत्वेन सह परोक्षतया अन्यदेशानां साहाय्येन च एतेषां भारतीयानां विमुक्त्यर्थं यतमानः अस्ति। विविध संक्लिष्टस्थितिषु विविधदेशेषु संसीवितान् भारतीयान् स्वदेशं प्रति भगीरथप्रयत्नेन अवश्यम् आनयति भारतीयसर्वकारः। गत 5 वर्षेषु एव पश्यामश्चेत् वन्दे भारत् इति दौत्यसंविधया 2020 तमे वर्षे विभिन्नेषु देशेषु विद्यमानभारतीयान् आनीतवन्तः अधिकारिणः। 2021 तस्मिन् वर्षेऽपि अफ्घानिस्तान् देशतः अमेरिकासैनिकाः यदा निष्क्रान्ताः, तत्र स्थानिकसर्वकार तालिबान् गणयोर्मध्ये यदा राजकीयसंक्षोभः प्राचलत्, तदा ऑपरेशन् देवीशक्ति इति नाम्ना तेन नियोगेन तत्रस्थाः भारतीयाः स्वदेशमानीताः। तदनु अस्मिन्नेव वर्षे अर्थात् 2023 तमे वर्षेऽपि ऑपरेशन् दोस्त् इति नाम्ना भूकम्पपीडितराष्ट्रेभ्यः अर्थात् तुर्की सिरियातः भारतीयाः रक्षिताः। सूडान् देशे तत्र सैन्यसर्वकारयोर्मध्ये संक्षोभः यदा प्राचलत्, ऑपरेशन् कावेरी द्वारा भारतीयाः स्वदेशमानीताः। किन्तु कतर् देशे अधुना कारागारवासिनां विषये अंशः ईषद् भिन्नः। अत्र अपराधः कः, तस्य पृष्ठभूमिकाम् ईषत् पश्यामः वयम्। अत्र कः अभियोगः? भारतीयनिवृत्तजलसेनाधिकारिणः इमे कतर् देशस्य युद्धोपकरणक्रयविक्रयसंस्थायाम् आर्गनैजेशन् that deals with defense equipment तत्र उद्योगिनः प्रभुत्वनिश्चित
नाविकापीठनिर्माणनिमित्तम् अर्थात् नेवल् बेस्, Qatar wanted to build a naval base. तदर्थम् इटलीदेशतः कस्यचन जलान्तर्गामिनः अर्थात् सबमरीन् निर्यातविषये इम्पोर्टिङ्ग् ए जलान्तर्गामी सबमरीन् इस्रेल् देशाय सूचनां प्रापितवन्तः इत्यभियोगः। अयम् अत्यन्तं गभीरः तीव्रतरः राजद्रोहः इति परिगण्यते। अयम् अपराधः निस्संशयं न निरूपितः अधुनापि। तथापि इस्रायेल् हमस् मध्ये अधुना प्रवर्तमानयुद्धं तदनु भारतीयप्रधानिनः इस्रायेल् पक्षस्य प्रत्यक्षसमर्थनम् इत्यंशाः एतेषां भारतीयबन्धकानाम् उद्धृतिकार्ये कुठाराघात इव अभूत्। सद्यैव राजद्रोह अपराधेन लाञ्छिताः इमे मृत्युदण्डेन मारणीयाः इति स्थानिक अधस्तनन्यायालयेन दण्डः श्रावितः। अस्य हठात् परिणामस्य कारणानि विश्लेषयामः वयमधुना। अस्य विपरिणामस्य विविधकारणानि उच्यन्ते विश्लेषकैः। स्थानिक युद्धोपकरणक्रयविक्रयसंस्थानां परस्परशत्रुता इति एकं कारणम्। हमस् उग्रवर्गस्य मुख्याः नायकाः सर्वे कतर् देशे एव निवसन्ति। न एतावन्मात्रम् अफ्घानिस्तानीयाः तालिबान् नायकानामपि मुख्यालयः अत्रैव वर्तते। एकया रीत्या महम्मदीयतीव्रवादिनां स्थावरोऽयं देशः इति वक्तुं शक्नुमः। गतमासे इस्रायेल् देशे प्रवृत्त उग्रप्रहारस्य खण्डनं यत् कृतं प्रधानमन्त्रिणा मोदीवर्येण, ततः परम् इस्रायेल् पक्षस्य यत् समर्थनं कृतं भारतेन, तस्य प्रतिचर्यारूपेण हमस् उग्रवर्गस्य प्रभावेण कतर् सर्वकारेण एवं बन्धकानां मृत्युदण्डः श्रावितः इति केचन वदन्ति। एवञ्च मध्यप्राच्ये पुरा भारतेन सह वाणिज्यावकाशाः बहवः आसन् कतर् देशेन सह, किन्तु यदारभ्य भारतीयानां सौदी अरेबिया, ओमान्, इजिप्ट्, इरान्, तुर्की अन्यैः मध्यप्राच्यदेशैः सह सत्सम्बन्धाः स्थापिताः, तस्मात् निसर्गतया कतर् देशेन सह भारतीयवाणिज्यस्य अनुपातः अर्थात् शेर् आफ् द ट्रेड् वाल्यूम् ह्रासं गतः। भारतं यथापूर्वं कतर् देशेन सह व्यापारस्य धननिवेशस्य मूल्यवृद्ध्यर्थं मूल्यवर्धनं कुर्यात् इति धिया अयमेकः तत्सर्वकारेण आधृतः कश्चन कुत्सितः उपायः इति अपरे वदन्ति। अपि च अत्र पाकिस्तानीयसैन्याधिकारिणः तेषां गूढचारिसंस्थाधिकारिणामपि कुतन्त्रं प्रवर्तते। यतोहि ये उद्योगावकाशाः कतर् देशे भारतीयान् आह्वयन्ति, न तथा पाकिस्तानीयान् वा बाङ्ग्लादेशीयान् वा आह्वयन्ति। कतर् सदृश महम्मदीयदेशेपि पाकिस्तानीयान् प्रति स्थानिकजनेषु नास्ति विश्वासः, तावान् विश्वासः नास्ति इति अत्र अवगम्यते। इदमसहमानः पाकिस्ताने वा कुतन्त्रमिदं तस्य पाकिस्तान् देशीयकुतन्त्रमिदम् इति केषाञ्चन वादः। भारते आगामिनि लोकसभानिर्वाचनमपि अस्मिन् समीकरणे मुख्यपात्रं पोषयति इत्यत्र नास्ति संशयः। यतोहि एतादृश अंशेषु प्रजाः अत्यन्तं भावुकाः भवन्ति। पाकिस्तानीयकारागारे बद्धस्य कुलभूषण् विषये इतोपि नास्ति सुमुखः निर्णयः। अतः निवृत्तसैन्याधिकारिणाम् एतेषां भारतीयानां बन्धविमोचनं न तावत् सुलभं कार्यम्। एतेभ्यः 7 भारतीयेभ्यो कुलभूषणस्य गतिः मा भूत् इत्येव आशास्महे। जय हिन्द।